ॐ वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्रीमहागणाधिपतये नमो नमः। श्रीदेवी नवरात्रि अष्टोत्तरशतनाम पूजां करिष्ये। प्रथमा शैलपुत्रीति द्वितीया ब्रह्मचारिणी तृतीया चान्नघण्टेति कूष्माण्डेति चतुर्धिकी पञ्चमा स्कन्दमातेति षष्ठा कात्यायनेति च सप्तमा कालरात्री च अष्टमा चेति भैरवी नवमा सर्वसिद्धिश्चात् नवदुर्गाः प्रकीर्तिताः। प्रथमं बाला त्रिपुरसुन्दरी अष्टोत्तरम्।